अथ निर्वेदपद्धतिः। प्रपद्ये पादुकां देवी परविद्यामिव स्वयं यामर्पयति दीनानां दयमानो जगद्गुरुः। प्रपद्ये पादुकां देवी परविद्यामिव स्वयं यामर्पयति दीनानां दयमानो जगद्गुरुः। अपि जन्मनि पादुके परस्मिन् अनघै कर्मभिरीदृशो भवेयम् य इमे विनयेन रङ्गभर्तुः समये त्वां पदयो समर्पयन्ति। परिवर्तयिता पितामहादीन् त्वमिवानन्दमसौ वहत्यनेहा। अधुनापि न शौरिपादुके त्वाम् अनघालम्बनमभ्युपैति चित्तम्। कमलाध्युषिते निधौ निरीहे सुलभे तिष्ठति रङ्गकोशमध्ये। त्वयि तत्प्रतिलम्बने स्थितायां परमन्विच्छति पादुके मनो मे। यद्यप्यहं तरलधीस्तव न स्मरेयं न स्मर्तुमर्हसि कथं भवति स्वयं मे। वत्से विहारकुतुकं कलयत्यवस्था का नाम केशवपदावनि वत्सलायाः। मातर्मुकुन्द करुणामपि निह्नुवानात् किं वा परं किमपि किल्बिषतो मदीयात्। गाढं गृहीत चरणागमनापदेशात् तत्प्रेरण प्रणयिनी तव चेन्न लीला। क्षीबासि काञ्चन पदावनि कैटभारेः पादारविन्दमकरन्दनिषेवणेन। देवि त्वदन्तिकजुषः कथमन्यता मे दीनाक्षराणि न शृणोषि दयाधिका त्वम्। मातस्त्वदर्पितभरस्य मुकुन्दपादे भद्रेतराणि यदि नाम भवन्ति भूयः। कीर्तिः प्रपन्नपरिरक्षण दीक्षितायाः किन्नत्रपेत तव काञ्चन पादरक्षे। दौवारिकद्विरसन प्रबलान्तरायैः दूये पदावनि दुराढ्यबिलप्रवेशैः। तद्रङ्गधाम निरपाय धनोत्तरायां त्वय्येव विश्रमयमंशुमनोरथं मे। व्यामोह्यतां त्रिविधतापमये निदाघे माया विशेषजनितासु मरीचिकासु। संस्पृष्टशौरिचरणाचरणावनि त्वं स्थेया स्वयं भवसि नश्चरमे पुमर्थे। अच्छेद्यया विषयवागुरया निबद्धान् दीनाञ्जनार्दनपदावनि सत्पथस्था। प्रायक्रमेण भवति परिगृह्य मौलौ कालेन मोचयति न कृपया सनाथा। संवाहिका चरणयोर्मणिपादरक्षे देवस्य रङ्गवसते दयिता ननु त्वं। कस्त्वां निवारयितुमर्हसि योजयन्तीं मातः स्वयं गुणगणेषु ममापराधान्। किं वा भविष्यति परं खलु शैकवृत्तेः एतावताप्यनुपजातमनेहसा मे। एकं तदस्ति यदि पश्यसि पादुके ते पद्मासहाय पदपङ्कज भोगसाम्यं। विविधविषयचिन्ता सन्तताभिश्चिरं मां जनितकलुषमित्तं देवि दुर्वासनाभिः। पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः परिमलपरिवाहैः पावनैर्वासयेथाः। शरणमधिगतस्त्वां शार्ङ्गिनः पादरक्षे सकृदपि विनियुक्तं त्वत्सपर्याधिकारे। पुनरपि कथमेनं हस्तमुत्तानयेयं धनमदमुदितानां मानवानां समाजे। यदि किमपि समीहे कर्म कर्तुं यतावत् प्रतिपदमुपजातैः प्रत्यवेयां निमित्तैः। अवधिरसि यदि त्वं तत्र नैमित्तिकानां शरणमिह न किं मे शौरिपादावनि स्याः। अन्तर्लीनैरघपरिकरैराविलाचित्तवृत्तिः शब्दादीनां परवशतया दुर्जयानीन्द्रियाणि। विष्णोपादप्रणयिनि चिरादस्य मे दुःखसिन्धोः पारं प्राप्यं भवति परया विद्यया वा त्वया वा। गोमायूणां मलयपवने तस्कराणां हिमांशौ दुर्वृत्तानां सुचरितमये सत्पथे त्वत्सनाथे
तत्त्वज्ञाने तरलमनसां शार्ङ्गिनः पादरक्षे नित्योद्वेगो भवति नियतेरीदृशी दुर्विनीतिः काले जन्तून् कलुषकरणे क्षिप्रमाकारयन्त्याः घोरं नाहं यमपरिषदो घोषमाकर्णयेयम् श्रीमद्रङ्गेश्वरचरणयोरन्तरङ्गैः प्रयुक्तम् सेवाह्वानं सपदि शृणुयां पादुका सेवकेति पाषाणकल्पमन्ते परिचितगौतमपरिग्रहण्यायात् पतिपदपरिचरणार्हं परिणमय मुकुन्द पादरक्षिणि मां पाषाणकल्पमन्ते परिचितगौतमपरिग्रहण्यायात् पतिपदपरिचरणार्हं परिणमय मुकुन्द पादरक्षिणि माम् इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे निर्वेदपद्धतेर् 31